क्रीडार्थं सृजसि प्रपञ्चमखिलम् क्रीडार्थं सृजसि प्रपञ्चमखिलम् क्रीडामृगास्ते जनाः क्रीडामृगास्ते जनाः यत्कर्माचरितं मया च भवतः यत्कर्माचरितं मया च भवतः प्रीत्यै भवत्येव तत् प्रीत्यै भवत्येव तत् शम्भो स्वस्य कुतूहलस्य करणं शम्भो स्वस्य कुतूहलस्य करणं मच्चेष्टितं निश्चितं मच्चेष्टितं निश्चितं तस्मान्मामकरक्षणं पशुपते तस्मान्मामकरक्षणं पशुपते कर्तव्यमेव त्वया कर्तव्यमेव त्वया क्रीडार्थं सृजसि प्रपञ्चमखिलं क्रीडामृगास्ते जनाः यत्कर्माचरितं मया च भवतः प्रीत्यै भवत्येव तत् शम्भो स्वस्य कुतूहलस्य करणं मच्चेष्टितं निश्चितं तस्मान्मामकरक्षणं पशुपते कर्तव्यमेव त्वया बहुविधपरितोष्पबाष्पपूरस्फुटपुलकाङ्कितचारुभोगभूमिम् बहुविधपरितोषबाष्पपूरस्फुटपुलकाङ्कितचारुभोगभूमिम् चिरपदफलकाङ्क्षि सेव्यमानां परमसदाशिव भावनां प्रपद्ये परमसदाशिव भावनां प्रपद्ये बहुविधपरितोषबाष्पपूरस्फुटपुलकाङ्कितचारुभोगभूमिम् चिरपदफलकाङ्क्षि सेव्यमानां परमसदाशिव भावनां प्रपद्ये अमितमुदमृतं मुहुर्दुहन्तीं विमलभवत्पदगोष्ठमावसन्तीं सदय पशुपते सुपुण्यपाकां मम परिपालय भक्तिधेनुमेकाम् अमितमुदमृतं मुहुर्दुहन्तीं विमलभवत्पदगोष्ठमावसन्तीं सदय पशुपते सुपुण्यपाकां मम परिपालय भक्तिधेनुमेकाम् 68వ శ్లోకం अमितमुदमृतं मुहुर्दुहन्तीं विमलभवत्पदगोष्ठमावसन्तीं सदय पशुपते सुपुण्यपाकां मम परिपालय भक्तिधेनुमेकाम् जडता पशुता कळङ्किता कुटिलचरत्वं च नास्ति मयि देव कुटिलचरत्वं च नास्ति मयि देव अस्ति यदि राजमौळे भवदाभरणस्य नास्मि किं पात्रम् भवदाभरणस्य नास्मि किं पात्रम् जडता पशुता कळङ्किता कुटिलचरत्वं च नास्ति मयि देव
अस्ति यदि राजमौळे भवदाभरणस्य नास्मि किं पात्रम्। 70వ శ్లోకం. అర్హసి రహసి స్వతంత్రబుద్ధ్యా అర్హసి రహసి స్వతంత్రబుద్ధ్యా వరివసితుం సులభః ప్రసన్నమూర్తిః వరివసితుం సులభః ప్రసన్నమూర్తిః అగణితఫలదాయకః ప్రభుర్మే అగణితఫలదాయకः ప్రభుర్మే జగదధికో హృది రాజశేఖరోస్తి